जनम जनेन जनिता जनम पाते जनेन यः जनम जनेन हरते तं देवं भज सांप्रतं यस्याज्ञया वातिवातः शीघ्रगामी च सांप्रतं यस्याज्ञया च तपनस्तपस्त्येव यथाक्षणं वर्षतीन्द्रो मृत्युश्चरति जन्तुषु यथाक्षणं दहत्यग्नेश्चन्द्रो भ्रमति शीतवान् मृत्योर्मृत्युं कालकालं यमस्य च यमं परं विभुं स्रष्टुश्च स्रष्टारं मातुश्च मातृकं भवे संहर्तारं च संहर्तुस्थं देवं शरणं व्रज को वा बन्धुश्च केषां वा सर्वबन्धुं भज प्रिये अहं को वा च त्वं का वा विधिना योजितः पुरा त्वया सार्धं कर्मणा च पुनस्तेन वियोजितः अज्ञानी कातरशोके विपत्तो न च पण्डितः सुखे दुःखे भ्रमत्येव कालनेमिक्रमेण च नारायणं तं सर्वेशं कान्तं यास्यसि निश्चितं तपःकृतं यदर्थं च पुरा बदरिकाश्रमे मया त्वं तपसा लब्धा ब्रह्मणस्तु वरेण च हर्यर्थे यत्तवत् तपो हरिं प्राप्स्यसि कामिनि वृन्दावने च गोविन्दं गोलोके त्वं लभिष्यसि अहं यास्यामि तल्लोकं तनुं त्यक्त्वा च दानवीं तत्र द्रक्ष्यसि मां त्वं च द्रक्ष्यामि त्वां च साम्प्रतम् आगमं राधिकाशापात् भारतं च सुदुर्लभं पुनर्यास्यामि तत्रैव खशोको मे शृणु प्रिये त्वं च देहं परित्यज्य दिव्यरूपं विधाय च तत्कालं प्राप्स्यसि हरिं मां कान्ते कातरा भव इत्युक्त्वा च दिनान्ते च तया सार्धं मनोहरं सुष्वापशोभने तल्पे पुष्पचन्दनचर्चिते नानाप्रकारविभवं चकाररत्नमन्दिरे रत्नप्रदीपसंयुक्ते स्त्रीरत्नं प्राप्य सुन्दरीं निनाय रजनीं राजा क्रीडाकौतुकमङ्गलैः कृत्वा वक्षसि तां कान्तां रुदतीमतिदुःखितां कृशोदरीं निराहारां निमग्नां शोकसागरे पुनस्तां बोधयामास दिव्यज्ञानेन ज्ञानवित् पुराकृष्णेन यद्दत्तं भाण्डभाण्डीरेतत्त्वमुत्तमं स च तस्यै ददौ सर्वं सर्वशोकहरं परं ज्ञानं सम्प्राप्य सा देवी प्रसन्नवदनेक्षणा क्रीडां चकारहर्षेण सर्वं मत्वेति नश्वरं तौ दम्पती च क्रीडन्तौ निमग्नौ सुखसागरे
पुलकाञ्चित् सर्वाङ्गौ मूर्छितौ निर्जने मुने अङ्गप्रत्यङ्गसंयुक्तौ सुप्रीतौ सुरतोत्सुकौ एकाङ्गौ च तथा तौ द्वौ चार्धनारीश्वरो यथा प्राणेश्वरं च तुलसी मेने प्राणाधिकं परं प्राणाधिकां च तां मेने राजा प्राणेश्वरीं सतीं तौ स्थितौ सुखसुप्तौ च तन्द्रितौ सुन्दरौ समौ सुवेशौ सुखसंभोगा अचेष्टौ सुमनोहरौ क्षणं सुचेतनौ तौ च कथयन्तौ रसाश्रयात् कथां मनोरमां दिव्याम् असन्तौ च क्षणं पुनः क्षणं चक्केलिसंयुक्तौ रसभावसमन्वितौ सुरते विरतिर्नास्ति तौ तद्विषयपण्डितौ सततं जययुक्तौ द्वौ क्षणं नैव पराजितौ इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां नामस्कन्दे नारायण नारदसंवादे शङ्खचूडेन सह देवानां षड्ग्रामोद्योगवर्णनं नाम विंशोऽध्यायः। अथैकविंशोऽध्यायः। श्रीनारायण उवाच श्रीकृष्णं मनसा ध्यात्वा रक्षकृष्णपरायणः ब्राह्मे मुहूर्ते चोत्ताय पुष्पतल्पान्म मनोहरात् रात्रिवास परित्यज्य स्नात्वा मङ्गलवारिणा धौते च वाससि धृत्वा कृत्वा तिलकमुज्ज्वलं चकाराह्निक कमावश्यमभीष्ट देववन्दनं दद्याज्य मधुलाजांश्च ददर्श वस्तुमङ्गलं रत्नश्रेष्ठं मणिश्रेष्ठं वस्त्रश्रेष्ठं च काञ्चनं ब्राह्मणेभ्यो ददौ भक्त्या यथा नित्यं च नारद अमूल्यरत्न यत्किञ्चिन्मुक्ता मणि मुक्ता माणिक्यहीरकं ददौ विप्राय गुरवे यात्रा मङ्गलहेतवे गजरत्नमश्वरत्नं धनरत्नं मनोहरम्।